करस्थे हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भूजामरसुरभिचिन्तामणिगणे शिरस्थे शीतांशौ चरणयुगलस्थेऽखिलशुभे कमर्थं दास्येऽहं भवतु भवदर्थं मम मनः। टीं त्रयी प्रति सर्वेषां स्वागतम्। अद्यतनचित्रणे अपरः श्लोकः परमेश्वरसम्बद्धः अवलोक्यते। श्रीमद्भिः शङ्कराचार्यैः विरचितायां शिवानन्दलहर्याम् अयं विशिष्टश्लोकः दृश्यते। यद्यपि अनेके श्लोकाः तत्र विलसन्ति, तथापि एषः श्लोकः चित्ताकर्षकः दृश्यते। अत्र परशिवं प्रति भक्तः किं समर्पयितुं शक्नोति इत्यमुं विचारम् अत्यन्तं सुन्दरया शैल्या शङ्कराचार्यैः वर्णितं दृश्यते। करस्थे हेमाद्रौ पूर्वतनं चित्रणं यदि स्मरन्ति, तत्र हेमाद्रिः अर्थात् स्वर्णपर्वतः सुमेरुः परशिवस्य धनुष्ट्वेन परिणतः इति त्रिपुरासुरसंहारप्रकरणे पुराणप्रसिद्धिं वयम् अवलोकितवन्तः। तथा च शिवस्य हस्ते यद्धनुः वर्तते तत् हेमाद्रिणा अर्थात् स्वर्णमयेन सुमेरुपर्वतेन रचितः। परमेश्वरस्य हस्ते सुवर्णस्य पर्वतः एव वर्तते। अतः सुवर्णादीनां समर्पणेन किमपि प्रयोजनं शिवाय कल्पनीयम् इति नास्ति। तस्य आज्ञापालकत्वेन कः वर्तते इति चेत् निकटस्थः धनपतिः कुबेरः परशिवस्य सविधे एव तस्य निवासस्थानस्य कैलासस्य समीपे एव अलकावत्यां तिष्ठन् शिवस्य आज्ञां पालयितुं सन्नद्धः वर्तते। यत्किञ्चिदपि परमेश्वरः इच्छति तत्कार्यं धनपतिः कुबेरः कर्तुं सन्नद्धः। अतः तादृशं किमपि दातव्यं नूतनतया किञ्चिदस्माकं निकटे वर्तते इति नास्ति। अस्तु, शिवस्य गृहं कीदृशम् इति चेत् शिवस्य गृहे स्वर्गभुवि उत्पन्ना अमरसुरभिः वर्तते, चिन्तामणिगणः वर्तते। चिन्तामणिर्नाम यत्किञ्चित् चिन्तयामः तत्सर्वं मणिः आदाय ददाति, अस्माकं चिन्ताञ्च निवारयति। तादृशानां चिन्तामणीनां गणः एव तत्र वर्तते। यद्यत् कामयितुं शक्यते तत्सर्वं दातुं शक्ता कामधेनुः सुरभिरपि तत्रैव वर्तते। तादृशेण अमरसुरभिचिन्तामणिगणेन पूर्णं गृहं परमेश्वरस्य। अतः सः यद् इच्छति तादृशं सर्वम् अस्माभिः दातव्यम् इति नूतनतया किञ्चित् नास्ति। अस्तु तर्हि परमेश्वरं शान्तं कर्तुं शीतं किञ्चित् वस्तु दातव्यं वा इति चेत् परमेश्वरस्य शिरसि एव शीतांशुः चन्द्रमाः विलसति। अतः शीतं किञ्चित् वस्तु दत्वा परमेश्वरस्य शान्तिकरणमपि व्यर्थं। सः स्वयम् अत्यन्तं शान्तः। अस्तु तर्हि मङ्गलकरं किञ्चित् दातव्यं वा इति चेत् सः स्वयमेव शङ्करः। शं शुभं करोति समग्रं जगत्प्रति इति सः शङ्करः इत्येव प्रसिद्धः। तस्य चरणयुगले एव अखिलम् अपि शुभं विलसति। अतः तस्य हस्ते हेमाद्रिः विलसति, साक्षात् धनपतिः निकटस्थः, गृहे कामधेनुः चिन्तामणिगणः इत्यादिकं सर्वं विलसति, शिरसि च स्वयं शीतांशुरेव भवति, चरणयुगले तु समस्तमपि शुभं विलसति। तादृशं सर्वं तव समिधे एतावता एव सम्पन्नमस्ति। नूतनतया भक्तः अहं किं वा दातुं शक्नुयाम् इति विचारं कुर्वन्ति शङ्कराचार्याः। विचारयित्वा अस्तु तर्हि एकं तु वस्तु तव सविधे नास्ति, तत् मम मनः यच्चञ्चलं सर्वत्र सञ्चरति तत् तव सविधे नास्ति, तदिदानीं तुभ्यं समर्पयामि इति अत्यन्तं विनयेन मनस्समर्पणपुरस्सरं शिवपूजायाः महत्त्वं प्रदर्शयन्ति शङ्कराचार्याः। तादृशं परमेश्वरं मनसि स्मरन्तः तस्मै मनस्समर्पणं कुर्मः इति कथयन् अत्र विरमामि। अग्रिमचित्रणे पुनर्मिलामः। धन्यवादाः।